अरुणप्रश्नः तैत्तिरीयारण्यकम्। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुवागंसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवागंसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। आपमापामपः सर्वा आहा अस्मादस्मादितोऽमृतः अग्निर्वायुश्च सूर्यश्च सहसञ्चस्करर्धिया वायवश्वारश्मिपतयः पतयः मरीच्यात्मानो अद्रुहः देवीर्भुवनसुवरीः पुत्रवत्वाय मे सुत। महानाम्नीर्महामानाः महसो महस्सस्वः देवी पर्जन्यसुवरीः पुत्रवत्वाय मे सुत। अपाश्नुष्णीमपारक्षः अपाश्नुष्णीमपारगम् अपाघ्रामपचावर्तिम् अपदेवीरितो हितः वज्रं देवीरजितागश्च भुवनं देवसुवरीः आदित्यानदितिं देवीं योनिनोर्ध्वमुदीषत। शिवा नः शन्तमा भवन्तु दिव्या आप ओषधयः सुम्रूढिका सरस्वती माते व्योम संदृशि स्मृतिः प्रत्यक्षमैतिह्यम् अनुमानश्चतुष्टयम् एतैरादित्यमण्डलम् सर्वैरेव विधास्यते सूर्यो मरीचिमादत्ते सर्वस्मान् भुवनादधि दधि तस्याः पाकविशेषेण स्मृतं कालविशेषणं नदीव प्रभवात् काचित् अक्षय्यात् यथा तान्नद्योऽभिसमायन्ति सोरुसत्ति न निवर्तते एवं नाना समुत्थानाः कालाः संवत्सरगश्रिताः अणुशश्च महाशश्च सर्वे समवयन्त्रितं सतैः सर्वैः समाविष्टः पुरुषन्न निवर्तते अभिसंवत्सरं विद्यात् तदेव लक्षणे। अणुभिश्च महद्भिश्च समारूढः प्रदृश्यते। संवत्सरः प्रत्यक्षेण नाधिसत्त्वः प्रदृश्यते। पटरो विक्लिधः पिङ्गः एतद्वरुणलक्षणं यत्रैतदुपदृश्यते सहस्रं तत्र नीयते। एकगं हि शिरो नानामुखे कृत्स्नं तद्ऋतुलक्षणम्। उभयतः सप्तेन्द्रियाणि जल्पितं त्वेव दीयते। शुक्लकृष्णे संवत्सरस्य दक्षिणवामयोः पार्श्वयोः तस्यैषा भवति। शुक्रन्ते अन्यद्यजन्तन्ते अन्यत् विषुरूपे अहनि द्यौरिवासि विश्वाहि माया अवसि स्वधावः। भद्रा ते पूषन्निहरातिरस्त्विति नात्र भुवनं न पूषा न पशवः नादित्यः संवत्सर एव प्रत्यक्षेण प्रियतमं विद्यात्। एतद्वै संवत्सरस्य प्रियतमगं रूपं योऽस्य महानर्थ उत्पत्स्यमानो भवति। इदं पुण्यं कुरुष्वेति तमाहरणं दद्यात्। साकञ्जानागं सप्तथमाहुरेकजं षडुद्यमा ऋषयो देवजा इति तेषामिष्टानि विहितानि धामशः। स्थात्रे रेजन्ते विकृतानि रूपशः। को नु मर्या अमिथितः सखा सखायमब्रवीत। जहा को अस्मदीशते यस्तित्याज सखी विदगं सखायं न तस्य वाच्यपि भागो अस्ति। यदिगं शृणोत्यलकगं शृणोति न हि प्रवेद सुकृतस्य पन्थामिति। ऋतुर्ऋतूनां नुद्यमानः विननादाभिधावः। षष्टिश्च त्रिगं शकावल्गाः शुक्लकृष्णौ च षाष्टिकौ। सारागवस्त्रैर्जरदक्षः वसन्तो वसुभिः सह संवत्सरस्य सवितुः प्रैषकृतकृत्प्रथमस्मृतः। अमूनादयतेत्यन्यान् अमोघंश्च परिरक्षतः। एता वाचः प्रयुज्यन्ते यत्रैतदुपदृश्यते एतदेव विजानीयात्। प्रमाणं कालपर्यये विशेषणं तु वक्ष्यामः। ऋतूनां तन्निबोधत। शुक्लवासा रुद्रगणः ग्रीष्मेणावर्तते सः। निजहन् पृथिवीं सर्वां ज्योतिषा आप्रतिख्येन सह। विश्वरूपाणि वासागंसि आदित्यानां निबोधत। संवत्सरेणं कर्मफलं वर्षाभिर्ददतागंसः। अदुःखो दुःखचक्षुरिव।